अथ श्रीकनकधारा स्तोत्रम्। ॐ अङ्गं हरिः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमतृपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेयाम् सा मे स्त्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदभिभ्रमदानि दक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दिवरोदरिसहोदरमिन्दिरायाः। आमीलिताक्षमधिगं मुदा मुकुन्दम् आनन्दकन्दमणिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन मम भुजङ्गशयाङ्गनायाः। बहवन्तरे मधुजितः श्रितकौस्तुभेयां हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडिडङ्गने वां मातुः समस्तजगतां महनीयमूर्तिर् भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमातिनि मन्मथेन मय्यापतेत्तदिह मन्तरमेक्षणार्धम् वन्दालसं च मकरालयकन्यकायाः। दद्यादयानुपवनो द्रबुडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायण प्रणयनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रां दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरेष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालिकनिभानिनायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सर्वोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षमुपासनाविधे सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहणे ममृताब्धिपुत्रीं।
कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मोभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते विबुध भाविताशयाः। ॐ अङ्गं हरिः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिर्वाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः मुग्धा मुहुर्विदधते वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सामे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदभिभ्रमदानदच्छम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईसन्निषेधतु मयि क्षणमीक्षणार्धम् इन्देवरोदर सहोदरमिन्दिरायाम् आमीलिताक्षमधिकं ममुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् अकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन मम भुजङ्गशयाङ्गनायाः महवन्तरे मधुजितः श्रितकौस्तुभेयाहारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्मृतियातरिडङ्गनेवां मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिहमन्तरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारामस्मिन्न किञ्चन विहङ्गसि सौभिषण्णे दुष्कर्मघरमपनीय चिराय दूरं नारायण प्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टभवदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरेष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाहं गीर्देवतीति करुणध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये हृत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवायै शक्त्यै नमोऽस्तु सतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षे त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि संकलयन्तु मान्यं यत्कटाक्षमवासनाभिधेः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। ॐ अङ्गं हरिः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरवाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः मुग्धा मुहुर्विदधते वदने मुरारिः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया शामे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदभिभ्रमदानदच्छम् आनन्दहेतुरधिकं मुरविद्विषोऽपि एषन्निषेधतु मयि क्षणमीक्षणार्धम् इन्देवरोदर सहोदरमिन्दिरायः आमीलिताक्षमधिकं ममुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितिकनेनिकपक्ष्मनेत्रं भूते भवेन मम भुजङ्ग
भुजङ्गशयाङ्गनायाः बहवन्तरे मधुजितः श्रितकौस्तुभेयाहारावली बहरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्मृतियात् दृढङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिहिमन्तरमेक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसितौ विषण्णे दुष्कर्म घरमपनीय चिराय दूरं नारायण प्रणयने नयनाम्बुवाः इष्टा विशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टभवदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः गीर्देवतीति करुणध्वज सुन्दरीति शाकम्भरीति सस्येखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षे त्वद्वन्दनानि दुरिताहरणोद्दितानि मामेव मातरि संकलयन्तु मान्ये यदकटाक्षमुपासनाभिधे सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिदेश्वरीं भजे सरसजनिलये सरोजहस्ते धवलतमांशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभे कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते बुभे बुधवाविताशयाः ॐ अङ्गं हरिः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमतृपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेयाम् सा मे स्त्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदभिभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि एषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्देवरोदरि सहोदरमिन्दिरायाः आमीलिताक्षमधिगं मुदा मुकुन्दम् आनन्दकन्दमणिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन मम भुजङ्गशयाङ्गनायाः बहवन्तरे मधुजितः श्रितकौस्तुभेयां हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडिडङ्गनेवां मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमातिनि मन्मथेन मय्यापतेत्तदिहिमन्तरमेक्षणार्धं
वन्दालसं च मकरालयकन्निकाय दद्यादयानुपवनो द्रबुडाम्बुधारा मस्मिन्न किञ्चन विहङ्गसि सौविषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायण प्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रां दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरेष्टां पुष्टिं प्रसिष्टमम पुष्करविष्टराय गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताये तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभानिनायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सर्वोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये यत्कटाक्षमुपासनाविधे सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतवांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहणे ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते विबुध भाविताशयाः ॐ अङ्गं हरिः पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिर्वाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः मुग्धा मुहुर्विदधते वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सामे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदभिभ्रमदान दच्छम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमीक्षणार्धम् इन्देवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिकं अमुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् अकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेर् मम भुजङ्गशयाङ्गनायाः महवन्तरे मधुजितः श्रितकौस्तुभे आहारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्मृतिया तरिडङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिहमन्तरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविडाम्बुधारामस्मिन्न किञ्चन विहङ्गसि सौभिषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायण प्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपदं सुलभं
लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरेष्टां पुष्टिं प्रसिष्ट मम पुष्करविष्टरायाहम् गीर्देवतीति करुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुभाक्षे त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्नि संकलयन्तु मान्ये यत्कटाक्षरमुपासनाभिधेः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाह्यनि विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर्पाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाहं स्तुवन्ते ये स्तुतिभिर्मोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः ॐ अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरवाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारिः प्रेमकृपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया शामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदभिभ्रमदानिदच्छम् आनन्दहेतुरधिकं मुरुविद्विषोऽपि एषन्निषेधतु मयि क्षणमेक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायः आमीलिताच्मधिकं ममुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितिकनेनिकपक्ष्मनेत्रं भूते भवेन मम भुजङ्गशयाङ्गनायहं बहवन्तरे मधुजितः श्रितकौस्तुभेयाहारावली हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्मृतियात् त्रिरङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मेन्दि सतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिहिमन्तरमेक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसितौ विषण्णे दुष्कर्मघरमपनीय चिराय दूरं नारायणप्रणयने नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टभवदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायः गीर्देवतीति करुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षे त्वद्वन्दनानि दुरिताहरणोद्दितानि मामेव मातर्नि संकलयन्तु मान्ये यत्कटाक्षमुपासनाभिधेः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर्पाङ्गैः
अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते बुभे बुधवाविताशयाः। ॐ आदिशङ्कराचार्यकृत श्रीकनकधारास्तोत्रं सम्पूर्णम्। ॐ श्रीमहालक्ष्म्यै नमो नमः।